हरि ओम। श्री गुरुचरिते श्री गुरुस्तुतिः। श्री वैष्णवैश गाणेश शौर्य शाक्त्यादिरूपधृक् दत्तात्रेयोस्त्वजोऽनन्तः सदा मे हृदि सद्गुरुः। योजोऽनन्तो गुणो रूपो निस्तृडेको क्रियोऽसृजत्। विश्वं धृत्वा षोडशांशं पुंरूपं योगमायया। दृश्यते ज्ञानदृष्ट्या यत्सहस्राक्षिशिरोऽङ्घ्रिसत्। रूपं यदङ्गसंस्थानैर्लोकव्यासः प्रकल्प्यते। नानावतारबीजं यदनन्तं यत्कलामुखैः। देवतिर्यङ्मुखं सृष्टमस्वतन्त्रं जगत्पुरु। गोभिः स्वार्थादानमीश सृष्टं नेशात्परं क्वचित्। देहेन्द्रियात्मजीवोत्थौ रागद्वेषा वियन्तुभित्। भूतेत्सोऽजो व्ययात्मापि सम्भवत्यात्ममायया। श्रेयोऽर्हसाधुगुप्त्यै स्वप्रकृतिस्थो युगे युगे। श्रुत्वा तत्कर्म निर्द्वन्द्वो मुच्यते कर्मबन्धनात्। न तथा कर्मसिद्धीप्सुर्द्वन्द्वात्मा भ्रान्तहृन्नरः। गुणकर्मभिदा सृष्टचातुर्वर्ण्यस्य सोऽव्ययः। कर्ताप्यकर्ता यैर्ज्ञातो बध्यन्ते कर्मभिर्नये। भूभारभूततद्वेष्य घाताय विविधास्तनूः। धृत्वा कण्टकवन्मत्वा कृतकार्यो जहात्यसौ। अस्यैवापूर्णकृत्या स्युस्तन्वस्तासूत्तमोत्तमा। तनुरेकास्ति दत्ताख्या कृपा सुस्मर्तृगामिनी। मुक्तैर्मुमुक्षुभिश्चान्यैर्ध्येया नान्येदृशी कलौ। कामदायस्य कस्यापि स्मृतिगामिन्यनुक्षणम्। विश्वं तथा न यो व्यक्तस्तद्यत्स्थं यो न तत्स्थितः। तद्यत्स्थं नैश्वराद्योगात् तद्भृत् तत्स्थो न वायुवत्। मा वशाद्यो वशो भीक्ष्णं व्यसृजत्तदबन्धनः। येनाध्यक्षेण मासूते जगद्वेदामलं नयम्। नृरूपेणावतीर्णं यत्तत्त्वाज्ञोऽसुरभावगः। न वेत्ति योगगम्यं यं सद्धर्मत्राणकारणम्। सोऽन्वर्थाख्यानसूयात्रिपुत्रो जज्ञे ज ईश्वरः। अचिन्त्याव्यक्तरूपोऽपि दत्तोऽर्च्यस्मृतितोषणः। परानन्दमयो विष्णुर्हृत्स्थो वेद्योऽप्यतीन्द्रियः। सदा सम्पूज्यते भक्तैर्भगवान् भक्तिभावनः। अचिन्त्यस्य कुतो ध्यानं कूटस्थावाहनं कुतः। क्वासनं विश्वसंस्थस्य पाद्यं पूतात्मनः कुतः। क्वानर्घोरुक्रमस्यार्घ्यं विष्णोराचमनं कुतः। निर्मलस्य कुतः स्नानं क्व निरावरणेऽम्बरम्। स्वसूत्रस्य कुतः सूत्रं निर्मलस्य च लेपनं। निस्तृशः सुमनोभिः किमक्लेद्यस्य धूपतः। स्वप्रकाशस्य दीपैः किं भक्ष्याद्यैर्जगद्भृतः। किन्देयं परितृप्तस्य विराजः क्व प्रदक्षिणाः। किमनन्तस्य नतिभिस्तौति को वागगोचरम्। अन्तर्बहिः प्रपूर्णस्य कथमुद्वासनं भवेत्।
सर्वतोऽपीत्यसम्भाव्यो भाव्यते भक्तिभावनः सेव्यसेवकभावेन भक्तैर्लीलानृविग्रहः तवेशातीन्द्रियस्यापि पारम्पर्याश्रुतां तनुं प्रकल्प्याश्मादावर्चन्ति प्रार्चयेर्चां मनोमयीम् कलशुश्लोकगीतेन भगवन् दत्तजागृहि भक्तवत्सलसामीप्यं कुरु मे मानसार्चने श्रीदत्तं खेचरीमुद्रामुद्रितं योगिसद्गुरुं सिद्धासनस्थं ध्यायेभिवरप्रदकरं हरिम् दत्तात्रेयाह्वयाम्यत्र परिवारैः सहार्चने श्रद्धा भक्त्येश्वरागच्छध्यातधाम्नाञ्जसा विभो सौवर्णं रत्नजडितं कल्पितं देवतामयं रम्यं सिंहासनं दत्त तत्रोपविशयन्कृते पाद्यं चन्दनकर्पूरसुरभिस्वादुवारिते गृहाणकल्पितं तेन दत्ताङ्घ्रिक्षालयामि ते गन्धाब्जतुलसीबिल्वशमीपत्राक्षतान्वितं साम्वर्घ्यं स्वर्णपात्रेण कल्पितं दत्तगृह्यताम् सुस्वाद्वाचमनीयाम्बुहैमपात्रेण कल्पितं तुभ्यमाचम्यतां दत्तमधुपर्कं गृहाण च पुष्पवासितसत्तैलमङ्गेष्वालिप्य दत्तभोः पञ्चामृतैश्च गाङ्गाद्भिः स्नानन्ते कल्पयाम्यहम् भक्त्या दिगम्बराचान्तजलेदं दत्तकल्पितं काषायपरिधानं तद्गृहाणैणेयचर्म च नानासूत्रधरैते ते ब्रह्मसूत्रे प्रकल्पिते गृहाणदैवतमये श्रीदत्तनवतन्तुके भूतिमृत्स्नासु कस्तूरीकेशरान्वितचन्दनम् रत्नाक्षताः कल्पितास्त्वामलङ्कुर्वेऽथ दत्ततैः सच्छमीबिल्वतुलसीपत्रैः सौगन्धिकैः सुमैः मनसा कल्पितैर्नानाविधैर्दत्तार्चयाम्यहम् लाक्षासिताभ्रश्रीवासश्रीखण्डागरुगुग्गुलैः युक्तोऽग्नियोजितो धूपो हृदा स्वीकुरु दत्ततम् स्वर्णपात्रे गोघृताक्तवर्तिप्रज्वालितं हृदा दीपं दत्तसकर्पूरं गृहाणस्वप्रकाशक सषड्रसं षड्विधान्नं नैवेद्यं गव्यसंयुतं कल्पितं हैमपात्रे ते भुङ्क्ष्व दत्तां वदः पिब प्रक्षाल्यास्यं करौचाद्भिर्दत्ताचम्यप्रगृह्यतां ताम्बूलं दक्षिणां हैमीं कल्पितानि फलानि च नीराज्यरत्नदीपैस्त्वां प्रणम्य मनसा च ते परितस्त्वत्कथोद्घातैः कुर्वे दत्तप्रदक्षिणाः मन्त्रवन्निहितो मूर्ध्नि दत्तते कुसुमाञ्जलिः कल्प्यन्ते मनसा गीतवाद्यनृत्योपचारकाः प्रेर्यमाणप्रेरकेण त्वया दत्तेरितेन ते कृतेयं मनसा पूजा श्रीमं स्तुष्टो भवानया दत्तमानसतल्पे मे सुखनिद्रां रहः कुरु रम्ये व्यायतभक्त्यामतूलिकाढ्ये सुवीजिते रसज्ञावशातारकं स्वादुलभ्यं गृहीतं कदाचिन्न ते नाम दत्त
क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त वियोन्यन्तरे दैवदार्ढ्याद्विभो प्रागृहीतं कदाचिन्न ते नाम दत्त क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त मया मातृगर्भस्थितिप्राप्तकष्टात् गृहीतं कदाचिन्न ते नाम दत्त क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त मया जातमात्रेण सम्मोहितेन गृहीतं कदाचिन्न ते नाम दत्त क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त मया क्रीडनासक्तचित्तेन बाल्ये गृहीतं कदाचिन्न ते नाम दत्त क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त मया यौवने ज्ञानतो भोगतोषाद् गृहीतं कदाचिन्न ते नाम दत्त क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त मया स्थाविरे निघ्नसर्वेन्द्रियेण गृहीतं कदाचिन्न ते नाम दत्त क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त ऋषिकेश मे वाङ्मनः कायजातं हरे ज्ञानतो विश्वसाक्षिन् क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त स्मृतो ध्यात आवाहितोऽस्यर्चितो वा न गीतस्तुतो वन्दितो वा न जप्तः क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त दयाब्धिर्भवदृङ्नसागाश्च मादृग्भवत्याप्तमन्तोर्भवान् मे शरण्यः यथालम्बनं भूर्हि भूनिःसृताङ्घ्रेरिति प्रार्थितं दत्तशिष्येण सारम् दत्तं वन्दे दशातीतं दयाब्धिं दहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवम् दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दावप्रियं दावं दासत्रं दारवर्जितं दिक्पं दिवसपं दिक्स्थं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दितिजार्चितं दीनपं दीधितिं दीप्तं दीर्घं दीपं च दीप्तगुं दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमं दुर्ज्ञेयं दुर्ग्रहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासोग्र्यं दुरासदं दूतं दूतप्रियं दूष्यं दूष्यत्रं दूरदर्शिपं दूरं दूरतमं दूर्वाभं दूराङ्गं च दूरगं देवार्च्यं देवपं देवं देयज्ञं देवतोत्तमं देहज्ञं देहिनं देशं देशिकं देहि जीवनं दैन्यं दैन्यहरं दैवं दैन्यदं दैविकान्तकं दैत्यघ्नं दैवतं दैर्घ्यं दैवज्ञं दैहिकार्तिदं दोषघ्नं दोषदं दोषं दोषित्रं दोर्द्वयान्वितं दोषज्ञं दोहपं दोषेड्बन्धुं दोर्ग्यं च दोहदं
दौरात्म्यघ्नं दौर्मनस्य हरं दौर्भाग्यमोचनं दौष्ट्यत्रं दौष्कुल्यदोषहरं दौर्हृद्यभञ्जनं दण्डज्ञं दण्डिनं दण्डं दम्भघ्नं दम्भिशासनं दन्त्यास्यं दन्तुरं दंशिघ्नं दण्ड्यज्ञं च दण्डदम् अनन्तानन्तनामानि सन्ति तेऽनन्तविक्रम वेदोऽपि चकितो यत्र नुर्वाग्हृद्दूरका कथा नामरूपगुणातीतभेदसङ्गविवर्जित एक एवाद्वितीयोऽसि परमात्मन् हि नाकवत् नामरूपगुणाभेदा मायाशक्तिरनेकता कल्पिता स्थूलधीभिस्ते महाकाशादिवद्विभो बहुरूपा प्रमेया ते मायैषा जगदीश्वर मन्यते मेऽहमित्यस्या रममाणो गुणेष्वसौ कारणं त्विदमेवात्र जगद्विपरिवर्तने येषां नाव्यक्तगम्योऽसि त्वमेव परमागतिः आसत्यलोकालोकास्ते पुनरावर्तिनोऽक्षर तस्मात्त एव धन्यास्युर्गृहीतं धाम यैस्तुते नानुमानेन ते धाम ग्रहीतुं शक्यते ह्यतः मृग्योऽसि पुरुषेणैव बुद्ध्यादिगुणहेतुभिः पुंस्त्वेऽप्यर्क इवान्धानां गोकल्पानामतीन्द्रिय स्वप्नेऽपि नैव ते वार्ता पुनः प्रत्यक्षता कुतः प्रेष्ठत्वद्भक्तसंयोगविवेकामलदृष्टिभिः साङ्ख्ययोगपरैर्धीरैः क्रमात्ते